मयि श्रवणाय पूर्णय समेकामाकामकामाय मुख्यं कामेश्वरो वै श्रवणो ददातु कुबेराय श्रवणाय महाराजाय नमः देवदेवादेवतोत्तमादेवता सार्वभौमा अखिलाण्डकोटि ब्रह्माण्डनायकस्यां ब्राह्म्यादि सप्तमातृका समेता श्री अन्नमदेवता वदिष्यामि ओम शांतिकविमंसिकां कुटिलपुण्यतलालंकृतां कुशेशयनिवेशिनीं कुटिलचित्तविद्वेषिणीं मदालसगतिप्रियां मनसि दारिराज्यश्रेयं मदन्तकुलपुण्यं मधुरभाषिणीम् आश्रये कुन्दमुकुलाग्रदन्तां कुङ्कुमपङ्केन रिक्तकुचवाराम् अनीलनीलदेहाम् अम्बामखिलाण्डनायकीं वन्दे ओङ्कारपञ्चरुषरुध्याना केलीकलकण्ठीम् आगमनविपुलमयूरीं पर्यामन्तर्विभावये गौरीं दयामानदीर्घनयनां देशीकरूपे विरश्रुताभ्युदयम् वामकुचलितवीणां वरदां सङ्गीतमातुकां वन्दे श्यामतनुसौकुमर्यां सौन्दर्यानन्दसम्पदन्नेचां करुणिमकरुणापूरां पदजलकल्लोललोचनां वन्दे नखमुखमुखलितवीणावादनवनवोल्लासां मुखमम्ममोदयतु मां मुक्ताताटङ्कमुग्धहासितं ते सरिगमपदनिरुतां तां वीणा सङ्क्रान्तहस्तां तां शान्तां मृदुलस्वातां कुचवरतां तां नमामि शिवकान्ताम् अवतु तटितटितोळिताडिताडिताटङ्कां वीणावादनवेलां कलये मातङ्गी नौमि सिद्धमातङ्गी मेषकमासे चनकं नित्यामद्युत्तमद्यवागं ते मातस्वरूपमनिशं मङ्गलसङ्गीतसौरभं वन्दे नवरत्नमार्गणे तुत्यः भक्त्युत्सवे वागीश्वरे साक्षात् इति श्रीशङ्करभगवत्पादविरचितं श्रीशामला नवरत्नमालिका स्तोत्रं सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः।